श्रीगुरुस्तुतिः। पुण्ये शिवरहस्येऽस्मिन् नीतिहासे शिवोदिते देव्या शिवेन कथिते देव्या स्कन्दाय मुदतः तदेतस्मिन् हि षष्ठासे षडास्य कमलोदिते पारमेश्वरविज्ञानं श्रुतमेतन्महागभीर महामाया तमस्तोम विनिवारणभास्करम् अस्याध्यायेककथनात् विज्ञानं महदश्नुते श्लोकस्य श्रवणेनापि जीवन्मुक्तो न संशयः एतद् ग्रन्थप्रवक्ता हि षण्मुखं शिव एव हि जैगीषव्यो महायोगी स एव श्रवणैर्हति भस्मरुद्राक्षधृङ्नित्यं सदा यत्याश्रमी मुनि एतद्ग्रन्थप्रवक्तां हि स्वगुरुन्नात्र संशय एतद्ग्रन्थप्रवक्ता हि परं ब्रह्म न संशयः एतद्ग्रन्थप्रवक्ता हि शिव एव न चापर एतद्ग्रन्थप्रवक्ता हि साक्षात् देवी न संशयः एतद्ग्रन्थप्रवक्ता हि गणेशो नात्र संशयः एतद्ग्रन्थप्रवक्ता हि स्कन्दः स्कन्दिततारकः एतद्ग्रन्थप्रवक्ता हि नन्दिकेशो न संशयः एतद्ग्रन्थप्रवक्ता हि दत्तात्रेयो मुनीश्वरः एतद्ग्रन्थप्रवक्ता हि दक्षिणामूर्तिरेव हि एतद्ग्रन्थार्थकथने भावने मुनयः सुरा एतद्ग्रन्थप्रवक्ता तु शिवो विघ्नेश्वरः स्वयं पिता हि जन्मदो दाता गुरुर्जन्म विनाशकः गुरुरेव शिव साक्षात् गुरुरेव शिवः स्वयं शिवोरुष्टे गुरुस्त्रात्रा गुरुरुष्टे न कञ्चन एतद्ग्रन्थपदाभ्यासे श्रद्धा वै कारणं परम् अश्रद्धानः पुरुषो नैतले समिहार्हति श्रद्धेव परमं ज्ञेयो जीवब्रह्मैककारणम् अस्ति ब्रह्मेति च श्रुत्वा भावयन् सन्त एव हि शिवप्रसादहीनो यो न तद्ग्रन्थार्विद् भवेत् भावग्राह्यो यमात्मायं पर एकः शिवो ध्रुवः सर्वमन्यत्परित्यज्य ध्यायेते शानमव्ययम् शिवज्ञानमिदं शुद्धं द्वैताद्वैतविनाशनम् अन्येषु च पुराणेषु इतिहासेषु न क्वचित् एतादृकं शिवं ज्ञानं श्रुतिसारमहोदयम् उक्तं साक्षात् शिवेनैतत् योगसाङ्ख्यविवर्जितं भावनामात्रसुलभम् भक्तिगम्यमनामयम् महानन्दप्रदं साक्षात् प्रसादेनैव लभ्यते तस्यैते कथितार्थाः प्रकाशन्ते महात्मनः एतद्ग्रन्थं गुरुः श्रुत्वा न पूजां कुरुते यदि श्वानयोनिशतं प्राप्य चण्डालः कोटिजन्मसु एतद्ग्रन्थस्य महात्म्यं न यजन्तीश्वरं हृदा न शुकरो भवत्येव सहस्रपरिवत्सरान् एतद्ग्रन्थार्थवक्तारमभ्यसूयेत यो द्विजः अनेकब्रह्मकल्पं च विष्ठायां जायते कृमि एतद्ग्रन्थार्थविद् ब्रह्मा स ब्रह्म भवति स्वयं किं पुनर्बहुनोक्तेन ज्ञानमेतद्विमुक्तिदम् पुण्ये शिवरहस्येऽस्मिन्
नीतिहासे शिवोदिते देव्या शिवेन कथिते देव्या स्कन्दाय मुदतः तदेतस्मिन् हि षष्ठासे षडास्य कमलोदिते पारमेश्वरविज्ञानं श्रुतमेतन्महागभीत् महामाया तमस्तोम विनिवारणभास्करम् अस्याध्यायेककथनात् विज्ञानं महदश्नुते श्लोकस्य श्रवणेनापि जीवन्मुक्तो न संशयः एतद्ग्रन्थप्रवक्ता हि षण्मुखं शिव एव हि जैगीषव्यो महायोगी स एव श्रवणेर्हति भस्मरुद्राक्षधृङ्नित्यं सदा यत्याश्रमी मुनिः एतद्ग्रन्थप्रवक्तां हि स्वगुरुन्नात्र संशयः एतद्ग्रन्थप्रवक्ता हि परं ब्रह्म न संशयः एतद्ग्रन्थप्रवक्ता हि शिव एव न चापरः एतद्ग्रन्थप्रवक्ता हि साक्षात् देवी न संशयः एतद्ग्रन्थप्रवक्ता हि गणेशो नात्र संशयः एतद्ग्रन्थप्रवक्ता हि स्कन्दः स्कन्दिततारकः एतद्ग्रन्थप्रवक्ता हि नन्दिकेशो न संशयः एतद्ग्रन्थप्रवक्ता हि दत्तात्रेयो मुनीश्वरः एतद्ग्रन्थप्रवक्ता हि दक्षिणामूर्तिरेव हि एतद्ग्रन्थार्थकथने भावने मुनयः सुरा एतद्ग्रन्थप्रवक्ता तु शिवो विघ्नेश्वरः स्वयं पिता हि जन्मदो दाता गुरुर्जन्म विनाशकः गुरुरेव शिव साक्षात् गुरुरेव शिवः स्वयं शिवो रुष्टे गुरुस्त्रात्रा गुरुरुष्टे न कञ्चन एतद्ग्रन्थपदाभ्यासे श्रद्धा वै कारणं परम् अश्रद्धानः पुरुषो नैतले समिहार्हति श्रद्धेव परमं ज्ञेयो जीवब्रह्मैक्यकारणम् अस्ति ब्रह्मेति च श्रुत्वा भावयन् सन्त एव हि शिवप्रसादहीनो यो न तद्ग्रन्थार्विद् भवेत् भावग्राह्यो यमात्मायं पर एकः शिवो ध्रुवः सर्वमन्यत् परित्यज्य ध्यायेतेषानमव्ययम् शिवज्ञानमिदं शुद्धं द्वैताद्वैतविनाशनम् अन्येषु च पुराणेषु इतिहासेषु न क्वचित् एतादृकं शिवं ज्ञानं श्रुतिसारमहोदयम् उक्तं साक्षात् शिवेनेतत् योगसाङ्ख्यविवर्जितम् भावनामात्रसुलभम् भक्तिगम्यमनामयम् महानन्दप्रदं साक्षात् प्रसादेनैव लभ्यते तस्यैते कथितार्थाः प्रकाशन्ते महात्मनः एतद्ग्रन्थं गुरुः श्रुत्वा न पूजां कुरुते यदि श्वानयोनिशतं प्राप्य चण्डालः कोटिजन्मसु एतद्ग्रन्थस्य महात्म्यं न यजन्तीश्वरं हृदा न शुकरो भवत्येव सहस्रपरिवत्सरान् एतद्ग्रन्थार्थवक्तारमभ्यसूयेत यो द्विजः अनेकब्रह्मकल्पं च विष्ठायां जायते कृमि एतद्ग्रन्थार्थविद् ब्रह्मा स ब्रह्म भवति स्वयं किं पुनर्बहुनोक्तेन ज्ञानमेतद्विमुक्तिदम् पुण्ये शिवरहस्येऽस्मिन् नीतिहासे शिवोदिते देव्या शिवेन कथिते
देव्या स्कन्दाय मुदतः तदेतस्मिन् हि षष्ठासे षडास्य कमलोदिते पारमेश्वरविज्ञानं श्रुतमेतन्महागभीत् महामाया तमस्तोम विनिवारणभास्करम् अस्याध्यायेककथनात् विज्ञानं महदश्नुते श्लोकस्य श्रवणेनापि जीवन्मुक्तो न संशयः एतद्ग्रन्थप्रवक्ता हि षड्मुखं शिव एव हि जैगीषव्यो महायोगी स एव श्रवणेर्हति भस्मरुद्राक्षधृङ्नित्यं सदा यत्याश्रमी मुनिः एतद्ग्रन्थप्रवक्तां हि स्वगुरुन्नात्र संशयः एतद्ग्रन्थप्रवक्ता हि परं ब्रह्म न संशयः एतद्ग्रन्थप्रवक्ता हि शिव एव न चापरः एतद्ग्रन्थप्रवक्ता हि साक्षात् देवी न संशयः एतद्ग्रन्थप्रवक्ता हि गणेशो नात्र संशयः एतद्ग्रन्थप्रवक्ता हि स्कन्दः स्कन्दिततारकः एतद्ग्रन्थप्रवक्ता हि नन्दिकेशो न संशयः एतद्ग्रन्थप्रवक्ता हि दत्तात्रेयो मुनीश्वरः एतद्ग्रन्थप्रवक्ता हि दक्षिणामूर्तिरेव हि एतद्ग्रन्थार्थकथने भावने मुनयः सुरा एतद्ग्रन्थप्रवक्ता तु शिवो विघ्नेश्वरः स्वयं पिता हि जन्मदो दाता गुरुर्जन्म विनाशकः गुरुरेव शिव साक्षात् गुरुरेव शिवः स्वयं शिवोरुष्टे गुरुस्त्रात्रा गुरुरुष्टे न कञ्चन एतद्ग्रन्थपदाभ्यासे श्रद्धा वै कारणं परम् अश्रद्धानः पुरुषो नैतले समिहार्हति श्रद्धेव परमं ज्ञेयो जीवब्रह्मैक्यकारणम् अस्ति ब्रह्मेति च श्रुत्वा भावयन् सन्त एव हि शिवप्रसादहीनो यो न तद्ग्रन्थार्विद् भवेत् भावग्राह्यो यमात्मायं पर एकः शिवो ध्रुवः सर्वमन्यत्परित्यज्य ध्यायेतेषानमव्ययम् शिवज्ञानमिदं शुद्धं द्वैताद्वैतविनाशनम् अन्येषु च पुराणेषु इतिहासेषु न क्वचित् एतादृकं शिवं ज्ञानं श्रुतिसारमहोदयम् उक्तं साक्षात् शिवेनेतत् योगसाङ्ख्यविवर्जितं भावनामात्रसुलभं भक्तिगम्यमनामयम् महानन्दप्रदं साक्षात् प्रसादेनैव लभ्यते तस्यैते कथितार्थाः प्रकाशन्ते महात्मनः एतद्ग्रन्थं गुरुः श्रुत्वा न पूजां कुरुते यदि श्वानयोनिशतं प्राप्य चण्डालः कोटिजन्मसु एतद्ग्रन्थस्य महात्म्यं न यजन्तीश्वरं हृदा न शुकरो भवत्येव सहस्रपरिवत्सरान् एतद्ग्रन्थार्थवक्तारमभ्यसूयेत यो द्विजः अनेकब्रह्मकल्पं च विष्ठायां जायते कृमि एतद्ग्रन्थार्थविद् ब्रह्मा स ब्रह्म भवति स्वयं किं पुनर्बहुनोक्तेन ज्ञानमेतद्विमुक्तिदम् पुण्ये शिवरहस्येऽस्मिन् नीतिहासे शिवोदिते देव्या शिवेन कथिते देव्या स्कन्दाय मुदतः तदेतस्मिन् हि षष्ठासे
षडास्य कमलोदिते पारमेश्वरविज्ञानं श्रुतमेतन्महागभीत् महामाया तमस्तोम विनिवारणभास्करम् अस्याध्यायेककथनात् विज्ञानं महदश्नुते श्लोकस्य श्रवणेनापि जीवन्मुक्तो न संशयः एतद्ग्रन्थप्रवक्ता हि षण्मुखं शिव एव हि जैगीषव्यो महायोगी स एव श्रवणेर्हति भस्मरुद्राक्षधृङ्नित्यं सदा यत्याश्रमी मुनिः एतद्ग्रन्थप्रवक्तां हि स्वगुरुन्नात्र संशयः एतद्ग्रन्थप्रवक्ता हि परं ब्रह्म न संशयः एतद्ग्रन्थप्रवक्ता हि शिव एव न चापरः एतद्ग्रन्थप्रवक्ता हि साक्षात् देवी न संशयः एतद्ग्रन्थप्रवक्ता हि गणेशो नात्र संशयः एतद्ग्रन्थप्रवक्ता हि स्कन्दः स्कन्दिततारकः एतद्ग्रन्थप्रवक्ता हि नन्दिकेशो न संशयः एतद्ग्रन्थप्रवक्ता हि दत्तात्रेयो मुनीश्वरः एतद्ग्रन्थप्रवक्ता हि दक्षिणामूर्तिरेव हि एतद्ग्रन्थार्थकथने भावने मुनयः सुरा एतद्ग्रन्थप्रवक्ता तु शिवो विघ्नेश्वरः स्वयं पिता हि जन्मदो दाता गुरुर्जन्म विनाशकः गुरुरेव शिव साक्षात् गुरुरेव शिवः स्वयं शिवोरुष्टे गुरुस्त्रात्रा गुरुरुष्टे न कञ्चन एतद्ग्रन्थपदाभ्यासे श्रद्धा वै कारणं परम् अश्रद्धानः पुरुषो नैतले समिहार्हति श्रद्धेव परमं ज्ञेयो जीवब्रह्मैककारणम् अस्ति ब्रह्मेति च श्रुत्वा भावयन् सन्त एव हि शिवप्रसादहीनो यो न तद्ग्रन्थार्विद् भवेत् भावग्राह्यो यमात्मायं पर एकः शिवो ध्रुवः सर्वमन्यत्परित्यज्य ध्यायेते शानमव्ययम् शिवज्ञानमिदं शुद्धं द्वैताद्वैतविनाशनम् अन्येषु च पुराणेषु इतिहासेषु न क्वचित् एतादृकं शिवं ज्ञानं श्रुतिसारमहोदयम् उक्तं साक्षात् शिवेनेतत् योगसाङ्ख्यविवर्जितं भावनामात्रसुलभं भक्तिगम्यमनामयम् महानन्दप्रदं साक्षात् प्रसादेनैव लभ्यते तस्यैते कथितार्थाः प्रकाशन्ते महात्मनः एतद्ग्रन्थं गुरुः श्रुत्वा न पूजां कुरुते यदि श्वानयोनिशतं प्राप्य चण्डालः कोटिजन्मसु एतद्ग्रन्थस्य महात्म्यं न यजन्तीश्वरं हृदा न शुकरो भवत्येव सहस्रपरिवत्सरान् एतद्ग्रन्थार्थवक्तारमभ्यसूयेत यो द्विजः अनेकब्रह्मकल्पं च विष्ठायां जायते कृमि एतद्ग्रन्थार्थविद्ब्रह्मा स ब्रह्म भवति स्वयं किं पुनर्बहुनोक्तेन ज्ञानमेतद्विमुक्तिदम् पुण्ये शिवरहस्येऽस्मिन् नितिहासे शिवोदिते देव्या शिवेन कथिते देव्या स्कन्दाय मुदतः तदेतस्मिन् हि षष्ठासे षडास्य कमलोदिते पारमेश्वरविज्ञानं
श्रुतमेतन्महागभीत् महामाया तमस्तोम विनिवारणभास्करम् अस्याध्यायेककथनात् विज्ञानं महदश्नुते श्लोकस्य श्रवणेनापि जीवन्मुक्तो न संशयः एतद्ग्रन्थप्रवक्ता हि षण्मुखं शिव एव हि जैगीषव्यो महायोगी स एव श्रवणैर्हति भस्मरुद्राक्षधृङ्नित्यं सदा यत्याश्रमी मुनिः एतद्ग्रन्थप्रवक्तां हि स्वगुरुन्नात्र संशयः एतद्ग्रन्थप्रवक्ता हि परं ब्रह्म न संशयः एतद्ग्रन्थप्रवक्ता हि शिव एव न चापरः एतद्ग्रन्थप्रवक्ता हि साक्षात् देवी न संशयः एतद्ग्रन्थप्रवक्ता हि गणेशो नात्र संशयः एतद्ग्रन्थप्रवक्ता हि स्कन्दः स्कन्दिततारकः एतद्ग्रन्थप्रवक्ता हि नन्दिकेशो न संशयः एतद्ग्रन्थप्रवक्ता हि दत्तात्रेयो मुनीश्वरः एतद्ग्रन्थप्रवक्ता हि दक्षिणामूर्तिरेव हि एतद्ग्रन्थार्थकथने भावने मुनयः सुरा एतद्ग्रन्थप्रवक्ता तु शिवो विघ्नेश्वरः स्वयं पिता हि जन्मदो दाता गुरुर्जन्म विनाशकः गुरुरेव शिव साक्षात् गुरुरेव शिवः स्वयं शिवोरुष्टे गुरुस्त्रात्रा गुरुरुष्टे न कञ्चन एतद्ग्रन्थपदाभ्यासे श्रद्धा वै कारणं परम् अश्रद्धानः पुरुषो नैतले समिहार्हति श्रद्धेव परमं ज्ञेयो जीवब्रह्मैक्यकारणम् अस्ति ब्रह्मेति च श्रुत्वा भावयन् सन्त एव हि शिवप्रसादहीनो यो न तद्ग्रन्थार्विद् भवेत् भावग्राह्यो यमात्मायं पर एकः शिवो ध्रुवः सर्वमन्यत्परित्यज्य ध्यायेते शानमव्ययम् शिवज्ञानमिदं शुद्धं द्वैताद्वैतविनाशनम् अन्येषु च पुराणेषु इतिहासेषु न क्वचित् एतादृकं शिवं ज्ञानं श्रुतिसारमहोदयम् उक्तं साक्षात् शिवेनैतत् योगसाङ्ख्यविवर्जितं भावनामात्रसुलभम् भक्तिगम्यमनामयम् महानन्दप्रदं साक्षात् प्रसादेनैव लभ्यते तस्यैते कथितार्थाः प्रकाशन्ते महात्मनः एतद्ग्रन्थं गुरुः श्रुत्वा न पूजां कुरुते यदि श्वानयोनिशतं प्राप्य चण्डालः कोटिजन्मसु एतद्ग्रन्थस्य महात्म्यं न यजन्तीश्वरं हृदा न शुकरो भवत्येव सहस्रपरिवत्सरान् एतद्ग्रन्थार्थवक्तारमभ्यसूयेत यो द्विजः अनेकब्रह्मकल्पं च विष्ठायां जायते कृमि एतद्ग्रन्थार्थविद् ब्रह्मा स ब्रह्म भवति स्वयं किं पुनर्बहुनोक्तेन ज्ञानमेतद्विमुक्तिदम् पुण्ये शिवरहस्येऽस्मिन् नितिहासे शिवोदिते देव्या शिवेन कथिते देव्या स्कन्दाय मोदतः तदेतस्मिन् हि षष्ठासे षडास्य कमलोदिते पारमेश्वरविज्ञानं श्रुतमेतन्महागभीत् महामाया तमस्तोम
विनिवारणभास्करम् अस्याध्यायेककथनात् विज्ञानं महदश्नुते श्लोकस्य श्रवणेनापि जीवन्मुक्तो न संशयः एतद् ग्रन्थप्रवक्ता हि षण्मुखं शिव एव हि जैगीषव्यो महायोगी स एव श्रवणेर्हति भस्मरुद्राक्षधृङ्नित्यं सदा यत्याश्रमी मुनि एतद्ग्रन्थप्रवक्तां हि स्वगुरुन्नात्र संशय एतद्ग्रन्थप्रवक्ता हि परं ब्रह्म न संशयः एतद्ग्रन्थप्रवक्ता हि शिव एव न चापर एतद्ग्रन्थप्रवक्ता हि साक्षात् देवी न संशयः एतद्ग्रन्थप्रवक्ता हि गणेशो नात्र संशयः एतद्ग्रन्थप्रवक्ता हि स्कन्दः स्कन्दिततारकः एतद्ग्रन्थप्रवक्ता हि नन्दिकेशो न संशयः एतद्ग्रन्थप्रवक्ता हि दत्तात्रेयो मुनीश्वरः एतद्ग्रन्थप्रवक्ता हि दक्षिणामूर्तिरेव हि एतद्ग्रन्थार्थकथने भावने मुनयः सुरा एतद्ग्रन्थप्रवक्ता तु शिवो विघ्नेश्वरः स्वयं पिता हि जन्मदो दाता गुरुर्जन्म विनाशकः गुरुरेव शिव साक्षात् गुरुरेव शिवः स्वयं शिवो रुष्टे गुरुस्त्रात्रा गुरुरुष्टे न कञ्चन एतद्ग्रन्थपदाभ्यासे श्रद्धा वै कारणं परम् अश्रद्धानः पुरुषो नैतले समिहार्हति श्रद्धेव परमं ज्ञेयो जीवब्रह्मैक्यकारणम् अस्ति ब्रह्मेति च श्रुत्वा भावयन् सन्त एव हि शिवप्रसादहीनो यो न तद्ग्रन्थार्विद् भवेत् भावग्राह्यो यमात्मायं पर एकः शिवो ध्रुवः सर्वमन्यत् परित्यज्य ध्यायेतेषानमव्ययम् शिवज्ञानमिदं शुद्धं द्वैताद्वैतविनाशनम् अन्येषु च पुराणेषु इतिहासेषु न क्वचित् एतादृकं शिवं ज्ञानं श्रुतिसारमहोदयम् उक्तं साक्षात् शिवेनैतत् योगसाङ्ख्यविवर्जितं भावनामात्रसुलभम् भक्तिगम्यमनामयम् महानन्दप्रदं साक्षात् प्रसादेनैव लभ्यते तस्यैते कथितार्थाः प्रकाशन्ते महात्मनः एतद्ग्रन्थं गुरुः श्रुत्वा न पूजां कुरुते यदि श्वानयोनिशतं प्राप्य चण्डालः कोटिजन्मसु एतद्ग्रन्थस्य महात्म्यं न यजन्तीश्वरं हृदा न शुकरो भवत्येव सहस्रपरिवत्सरान् एतद्ग्रन्थार्थवक्तारमभ्यसूयेत यो द्विजः अनेकब्रह्मकल्पं च विष्ठायां जायते कृमि एतद्ग्रन्थार्थविद् ब्रह्मा स ब्रह्म भवति स्वयं किं पुनर्बहुनोक्तेन ज्ञानमेतद्विमुक्तिदम् पुण्ये शिवरहस्येऽस्मिन् नितिहासे शिवोदिते देव्या शिवेन कथिते देव्या स्कन्दाय मुदतः तदेतस्मिन् हि षष्ठासे षडास्य कमलोदिते पारमेश्वरविज्ञानं श्रुतमेतन्महागभीत् महामाया तमस्तोम विनिवारणभास्करम् अस्याध्यायेककथनात्
विज्ञानं महदश्नुते श्लोकस्य श्रवणेनापि जीवन्मुक्तो न संशयः एतद्ग्रन्थप्रवक्ता हि षण्मुखं शिव एव हि जैगीषव्यो महायोगी स एव श्रवणेर्हति भस्मरुद्राक्षधृङ्नित्यं सदा यत्याश्रमी मुनिः एतद्ग्रन्थप्रवक्तां हि स्वगुरुन्नात्र संशयः एतद्ग्रन्थप्रवक्ता हि परं ब्रह्म न संशयः एतद्ग्रन्थप्रवक्ता हि शिव एव न चापरः एतद्ग्रन्थप्रवक्ता हि साक्षात् देवी न संशयः एतद्ग्रन्थप्रवक्ता हि गणेशो नात्र संशयः एतद्ग्रन्थप्रवक्ता हि स्कन्दः स्कन्दिततारकः एतद्ग्रन्थप्रवक्ता हि नन्दिकेशो न संशयः एतद्ग्रन्थप्रवक्ता हि दत्तात्रेयो मुनीश्वरः एतद्ग्रन्थप्रवक्ता हि दक्षिणामूर्तिरेव हि एतद्ग्रन्थार्थकथने भावने मुनयः सुरा एतद्ग्रन्थप्रवक्ता तु शिवो विघ्नेश्वरः स्वयं पिता हि जन्मदो दाता गुरुर्जन्म विनाशकः गुरुरेव शिव साक्षात् गुरुरेव शिवः स्वयं शिवो रुष्टे गुरुस्त्रात्रा गुरुरुष्टे न कञ्चन एतद्ग्रन्थपदाभ्यासे श्रद्धा वै कारणं परम् अश्रद्धानः पुरुषो नैतले समिहार्हति श्रद्धेव परमं ज्ञेयो जीवब्रह्मैक्यकारणम् अस्ति ब्रह्मेति च श्रुत्वा भावयन् सन्त एव हि शिवप्रसादहीनो यो न तद्ग्रन्थार्विद् भवेत् भावग्राह्यो यमात्मायं पर एकः शिवो ध्रुवः सर्वमन्यत् परित्यज्य ध्यायेते शानमव्ययम् शिवज्ञानमिदं शुद्धं द्वैताद्वैतविनाशनम् अन्येषु च पुराणेषु इतिहासेषु न क्वचित् एतादृकं शिवं ज्ञानं श्रुतिसारमहोदयम् उक्तं साक्षात् शिवेनैतत् योगसाङ्ख्यविवर्जितम् भावनामात्रसुलभम् भक्तिगम्यमनामयम् महानन्दप्रदं साक्षात् प्रसादेनैव लभ्यते तस्यैते कथितार्थाः प्रकाशन्ते महात्मनः एतद्ग्रन्थं गुरुः श्रुत्वा न पूजां कुरुते यदि श्वानयोनिशतं प्राप्य चण्डालः कोटिजन्मसु एतद्ग्रन्थस्य महात्म्यं न यजन्तीश्वरं हृदा न शुकरो भवत्येव सहस्रपरिवत्सरान् एतद्ग्रन्थार्थवक्तारमभ्यसूयेत यो द्विजः अनेकब्रह्मकल्पं च विष्ठायां जायते कृमि एतद्ग्रन्थार्थविद् ब्रह्मा स ब्रह्म भवति स्वयं किं पुनर्बहुनोक्तेन ज्ञानमेतद्विमुक्तिदम् पुण्ये शिवरहस्येऽस्मिन् नितिहासे शिवोदिते देव्या शिवेन कथिते देव्या स्कन्दाय मोदतः तदेतस्मिन् हि षष्ठासे षडास्य कमलोदिते पारमेश्वरविज्ञानं श्रुतमेतन्महागभीत् महामायातमस्तोम विनिवारणभास्करम् अस्याध्यायेककथनात् विज्ञानं महदश्नुते श्लोकस्य श्रवणेनापि
जीवन्मुक्तो न संशयः एतद्ग्रन्थप्रवक्ता हि षड्मुखं शिव एव हि जैगीषव्यो महायोगी स एव श्रवणेर्हति भस्मरुद्राक्षधृङ्नित्यं सदा यत्याश्रमी मुनिः एतद्ग्रन्थप्रवक्तां हि स्वगुरुन्नात्र संशयः एतद्ग्रन्थप्रवक्ता हि परं ब्रह्म न संशयः एतद्ग्रन्थप्रवक्ता हि शिव एव न चापरः एतद्ग्रन्थप्रवक्ता हि साक्षात् देवी न संशयः एतद्ग्रन्थप्रवक्ता हि गणेशो नात्र संशयः एतद्ग्रन्थप्रवक्ता हि स्कन्दः स्कन्दिततारकः एतद्ग्रन्थप्रवक्ता हि नन्दिकेशो न संशयः एतद्ग्रन्थप्रवक्ता हि दत्तात्रेयो मुनीश्वरः एतद्ग्रन्थप्रवक्ता हि दक्षिणामूर्तिरेव हि एतद्ग्रन्थार्थकथने भावने मुनयः सुरा एतद्ग्रन्थप्रवक्ता तु शिवो विघ्नेश्वरः स्वयं पिता हि जन्मदो दाता गुरुर्जन्म विनाशकः गुरुरेव शिव साक्षात् गुरुरेव शिवः स्वयं शिवो रुष्टे गुरुस्त्रात्रा गुरुरुष्टे न कञ्चन एतद्ग्रन्थपदाभ्यासे श्रद्धा वै कारणं परम् अश्रद्धानः पुरुषो नैतले समिहार्हति श्रद्धेव परमं ज्ञेयो जीवब्रह्मैक्यकारणम् अस्ति ब्रह्मेति च श्रुत्वा भावयन् सन्त एव हि शिवप्रसादहीनो यो न तद्ग्रन्थार्विद् भवेत् भावग्राह्यो यमात्मायं पर एकः शिवो ध्रुवः सर्वमन्यत्परित्यज्य ध्यायेतेषानमव्ययम् शिवज्ञानमिदं शुद्धं द्वैताद्वैतविनाशनम् अन्येषु च पुराणेषु इतिहासेषु न क्वचित् एतादृकं शिवं ज्ञानं श्रुतिसारमहोदयम् उक्तं साक्षात् शिवेनेतत् योगसाङ्ख्यविवर्जितम् भावनामात्रसुलभम् भक्तिगम्यमनामयम् महानन्दप्रदं साक्षात् प्रसादेनैव लभ्यते तस्यैते कथितार्थाः प्रकाशन्ते महात्मनः एतद्ग्रन्थं गुरुः श्रुत्वा न पूजां कुरुते यदि श्वानयोनिशतं प्राप्य चण्डालः कोटिजन्मसु एतद्ग्रन्थस्य महात्म्यं न यजन्तीश्वरं हृदा न शूकरो भवत्येव सहस्रपरिवत्सरान् एतद्ग्रन्थार्थवक्तारमभ्यसूयेत यो द्विजः अनेकब्रह्मकल्पं च विष्ठायां जायते कृमि एतद्ग्रन्थार्थविद् ब्रह्मा स ब्रह्म भवति स्वयं किं पुनर्बहुनोक्तेन ज्ञानमेतद्विमुक्तिदम् श्रीशिवरहस्ये शङ्कराख्ये षष्ठांशे ऋभुनिदाघसंवादे निदाघकृतगुरुस्तुतिवर्णनम् श्रीगुरुर्पणमस्तु। ॐ श्रीगुरुवे नमः।